गत्वा सान्दीपनिम् अद चतुष्षष्टिमात्रैः अहोभिः गत्वा सान्दीपनिमद चतुष्षष्टिमात्रैरहोभिः सर्वज्ञः त्वं सह मुसलिना सर्वविद्या गृहीत्वा सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनाद् आहृतं दक्षिणार्थं पुत्रं नष्टं यमनिलयनादाहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरम् अगाः नादयन् पाञ्चजन्यं दत्त्वा तस्मै निजपुरमगा नादयन् पाञ्चजन्यम् गत्वा सान्दीपनिमद चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगा नादयन् पाञ्चजन्यम् स्मृत्वा स्मृत्वा पशुपसुदृशः प्रेम भारप्रणुन्नाः कारुण्येन त्वम् अभिविवशः प्राहिणोः उद्धवं तम् स्मृत्वा स्मृत्वा पशुपसुदृशः प्रेमभारप्रणुन्ना कारुण्येन त्वमभिविवशः प्राहिणोरुद्धवं तम् किञ्जामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् किञ्जामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् स्मृत्वा स्मृत्वा पशुपसुदृश प्रेमभारप्रणुन्ना कारुण्येन त्वमभिविवश प्राहिणोरुद्धवं तम् किञ्चामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्योद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वद् माहात्म्य प्रतिमपिशुनं त्वद्माहात्म्यप्रतिमपिशुनं गोकुलं प्राप्य सायं त्वन्माहात्म्यप्रतिमपिशुनं गोकुलं प्राप्य सायं त्वद् वार्ताभिः बहु सह रमयामास नन्दं यशोदां त्वद्वार्ताभिर्बहु स रमयामास नन्दं यशोदां प्रातः दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः प्रातर्दृष्ट्वा मणिमयरथं शङ्किता पङ्कजाक्ष्या श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्या समीयुः त्वन्माहात्म्यप्रतिमपिशुनं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहु स रमयामास नन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किता पङ्कजाक्ष्या श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्या समीयुः
दृष्ट्वा च एनं चैनं त्वद् उपमलसद् वेशभूष अभिरामं त्वदुपमलसद्वेशभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितानि उच्चगैः तानि तानि दृष्ट्वा चैनं त्वदुपमलसद्वेशभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितानि उच्चगैस्तानि तानि विलसितान्युच्चगैस्तानि तानि रुद्ध आलापाः रुद्धालापा कथमपि पुनः गद्गदां पुनर्गद्गदां वाजमूजो सौजन्यादीन् निजपरभिदाम् अभिअलं निजपरभिदामप्यलं विस्मरन्त्या सौजन्यादीन् निजपरभिदामप्यलं विस्मरन्त्या दृष्ट्वा चैनं त्वदुपमलसद्वेशभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान्युच्चगैस्तानि तानि रुद्धालाभा कथमपि पुनर्गद्गदां वाजमूजो सौजन्यादीन् निजपरभिदामप्यलं विस्मरन्त्या श्रीमन् किं त्वं पितृजनकृते प्रेषितः निर्दयेन क्व असौ कान्तः नगरसुदृशां हा हरे नादा पायाः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नादपाय आश्लेषाणाम् अमृतवपुषः हन्तते चुम्बनानाम् आश्लेषाणाम् अमृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नादपाय आश्लेषाणाममृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा रासक्रीडालुलितललितं विश्लदद् केशपाशं मन्द उद्भिन्न श्रमजलकणं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं रासक्रीडालुलितललितं विश्लदत्केशपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शय इति प्रेमोन्मादद भुवनमदन त्वद् प्रियाः त्वां विलेभुः रासक्रीडालुलितललितं विश्लदत्केशपाशं मन्दोद्भिन्नश्रमजलगणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेदे प्रेमोन्मादाद् भुवनमदन त्वत्प्रियास्त्वां विलेपो एवं प्रायैः विवशवदनैः आगुला गोपिकाः ताः त्वद् सन्देशैः
प्रकृतिम् अनयद् सः अध विज्ञानगर्भैः। एवं प्रायैर्विवशवचनैराकुला गोपिकास्तास्तुत्सन्देशै प्रकृतिमनयद् सोद विज्ञानगर्भै। भूयः ताभिः मुदितमतिभिः त्वन्मयीभिः वधूभिः तद् वार्ता सरसम् अनयद् कानिचिद् वासराणि। भूयस्ताभिर्मुदितमतिभिस्तन्मयीभिर्वधूभिस्तद्वार्ता सरसमनयद् कानिचित् वासराणि। एवं प्रायैर्विवशवचनैराकुला गोपिकास्ता स्तुत्सन्देशै प्रकृतिमनयत् सोद विज्ञानगर्भै। भूयस्ताभिर्मुदितमतिभिस्तन्मयीभिर्वधूभिस्तद्वार्ता सरसमनयद् कानिचित् वासराणि। त्वद् प्रोद्गानैः सहितम् अनिशं सर्वतः गेहकृत्यम्। त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यम्। त्वद् वार्ता एव त्वद्वार्तैव प्रसरति मिदः मिद सा एव सैव च उल्स्व अपलापः चोल्स्वापलाप चेष्टाः प्रायः त्वद् अनुकृतयः त्वद् मयम् प्रायस्त्वदनुकृतयस्त्वन्मयम् सर्वम् एवं सर्वमेवम्। चेष्टा प्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयाद् उद्धवः अयं विस्मयादुद्धवोऽयं। दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयं। त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यम्। त्वद्वार्तैव प्रसरति मिद सैव चोल्स्वापलाप चेष्टा प्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम्। राधाया मे प्रियतमम् इदं मल्प्रिया एवं ब्रवीति। राधाया मे प्रियतममिदं मल्प्रियैवं ब्रवीति। त्वं किं मौनं कलयसि सखे मानिनि मल्प्रिया इव। त्वं किं मौनं कलयसि सखे मानिनि मल्प्रियेव। इति आदि एव इत्यादि एव इत्याद्येव प्रवदति सखे त्वल्प्रियः निर्जने। माम् इत्थं वादैः अरमयद् अयम्। मामित्थं वादैररमयदयं त्वल्प्रियाम् उल्पलाक्षीम् त्वत्प्रियाम् उल्पलाक्षीम् इत्याद्येव प्रवदति सखी त्वल्प्रियो निर्जने। मामित्थं वादैररमयदयं त्वल्प्रियामुल्पलाक्षीम्। राधाया मे प्रियतममिदं मल्प्रियैवं ब्रवीते। त्वं किं मौनं कलयसि सखे मानिनि मल्प्रियेव। इत्याद्येव प्रवदति सखे त्वल्प्रियो निर्जने। मामित्थं वादैररमयदयं त्वल्प्रियामुल्पलाक्षीम्। एवं भक्तिः सकलभुवने न ईक्षिता न श्रुता वा किं शास्त्र औगैः किम् इह तपसा गोपिका
गोपिकाभ्यः नमः अस्तु, गोपिकाभ्यो नमोऽस्तु। एवं भक्ति सकलभुवने न ईप्सिता नेच्छिता न श्रुता वा किं शास्त्र औगैः किमिह तपसा गोपिकाभ्यो नमः अस्तु नमोऽस्तु। इति इत्यानन्दाकुलमुपगतं गोकुलाद् उद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि माम् आमयौगात्। एवं भक्ति सकलभुवने नेच्छिता न श्रुता वा किं शास्त्रौघै किमिह तपसा गोपिकाभ्यो नमोऽस्तु। इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामामयौगात्।